अमायताति महता प्रतिशब्दो महानभूत् चुक्षुभुः सकला लोकाः समुद्राश्च विकम्पिरे स्वाहा चचारवसुधा चेलुः सकलाश्रमहीधराः जयेत देवाष्टमुदातामोजुः सिंहवाहिनीं स्वाहा तुष्टुपुर्मरयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यपमरारय स्वाहा सन्नद्धा किल सैन्यास्ते समस्तस्तुरुदायुधाः आक्यमेतादिक्रोधादाभाष्यमविशासुरः स्वाहा अभ्यधावतं शब्दमशैशैरसुरेवृतः सददर्श ततो देवीं व्याप्तलोकत्रयां दिशः स्वाहा पादाक्रान्त्यानतभवं किरीटो लिखिताम्बरा शोभिता शेषपादालां धनुर्जानिस्वनेन तां स्वाहा दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां ततः प्रवृते युद्धं तया देव्या सुरद्विषां स्वाहा शस्त्रास्त्रे बहुधा मुक्तैरादीपितदिगन्तरा महिषासुरसेनानी चिक्षुराख्यो महासुरः स्वाहा युयुधे सामरश्चान्यै चतुरङ्गबलान्वितः रथानामैदेशद्विरदग्राख्यो महासुरः स्वाहा अयुध्यदायुधानां च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुधैरसलो महासुरः स्वाहा अयुधानां च देशद्भिर्भास्कलो युधेरणे रचपादिसहस्रौधेरनेकैः परिवारितः स्वाहा वृतो रथानां कोट्या च युद्धे तस्मिन्नयुध्यत बिडालाख्यो युधानां च पञ्चाशद्भिरथायुधैः स्वाहा युयुधे संयुधे तत्र रथानां परिवारितः अन्ये च तत्रायुधयोर्धनाग्रहे वृथा स्वाहा युयुधुः संयुधे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैः सुराणां दन्तिनां तथा स्वाहा हयानां च वृतो युद्धे तत्राभून्महिषासुरः तोमरेभिर्कृपालैश्च शक्तिभिर्मुसलैस्तथा स्वाहा युयुधुः संयुगे देव्या खड्गैः परशुकटिशैः केचित् चिक्षुः शक्तिः केचित् पाशांस्तथा परे स्वाहा देवीं खड्गप्रहारैः सुतेतां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका स्वाहा लीलयैव प्रयच्छेदनिशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः स्वाहा मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो दुदुसरो देव्या वाहनकेसरी स्वाहा चचारसर्वमेश्वरः